अध्याय पहिला श्लोक 33 ते 39. येषामर्थे काङ्क्षितन्नो राज्यं भोगास् सुखानि च त इमेव स्थिता युद्धे प्राणांस् त्यक्त्वा धनानि च आचार्या पितरः पुत्रास् तथैव च पितामहाः मातुलाश्वशुराः पौत्राश्च शालाः सम्बन्धिनस्तथा एतान्न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतौ किन्नु मही कृते निहत्य धार्तराष्ट्रान्न का प्रीतिः स्याज्जनार्दन पापमेवाश्रयेदस्मान् हत्वेतानाततायिनः तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यपेतेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कथं न ज्ञेयमस्माभिः पापादस्मान्निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन